चतुर्मुखमुखाम्भोजवनहंसवधूर्मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती। श्री गुरुभ्यो नमः। केन्द्रीय संस्कृत विश्वविद्यालयस्य वित्तसहायेन अनुष्ठीयमानायाम् अस्यां भगवद्गीता कार्यशालायाम् अद्य तृतीयं दिनं वर्तते। तत्र प्रथमं सत्रम् इदानीं तृतीयदिनस्य प्रथमसत्रं भवति। अस्मिन् दिने 4 सत्राणि भविष्यन्ति। तेषु चतुर्षु अपि सत्रेषु अष्टमाध्यायादारभ्य प्रतिसत्रम् एकैकः अध्यायः इति क्रमेण विचार्यन्ते। तत्र विशिष्टविचारः क्रियते। तदर्थम् अत्र आगताः भवन्ति। मतत्रयेपि निष्णाताः इत्यपि, परन्तु विशिष्य तत्तन्मते ते उपन्यासं करिष्यन्ति इदानीम्। अतः एते तावत् अत्र ये समागताः ते सर्वेपि तरुणाः एवं विद्वांसः। नाम सामान्यतया उच्यते विद्यावतां भागवते परीक्षा नैषधं विद्वदौषधम् इति काव्यादिविषयेषु। इदानीं तु विद्यावतां तेनाली मध्ये परीक्षा भवति। तेनाल्यां यदि परीक्षा दत्ता अस्ति, उत्तीर्णता प्राप्ता वर्तते, ते तु अवश्यं विद्वांसः एव भवितुम् अर्हन्ति। तादृशी योग्यता वर्तते एतेषां सर्वेषां। तत्र अद्वैत वेदांत विषये अस्मान् बोधयितुम् आगताः सन्ति कोळेदत्तशर्माणः। तानहं मञ्चम् अलङ्कुर्वन्तु इति प्रार्थये। एते महान्तः इदानीं मैसूर् मध्ये सच्चिदानन्द विद्यापीठे अध्यापकाः सन्ति। तेनाली परीक्षायां वेदान्तशास्त्रे अस्माकं मणिद्राडमहोदयानां ये शिष्याः वर्तन्ते, कुप्पा विश्वनाथाचार्याः इति तिरुपतौ ते अध्यापकाः सन्ति। तेषाम् अधीने एतैः वेदान्त अध्ययनं कृतमस्ति। तेनाली परीक्षायां शृङ्गगिरौ तैः उपाधिः प्राप्ता वर्तते। वेदान्तरत्नम्, अद्वैतवेदान्तरत्नम् इति, एवं वेदान्तशिरोमणिः इति उपाधिः प्राप्तः वर्तते। एवं अनेकेषु शास्त्रेषु ते विद्वांसः वर्तन्ते, परन्तु अत्र अस्माकं प्रार्थनाम् अङ्गीकृत्य अद्वैतवेदान्तरीत्या भगवद्गीतायाः विवरणं कर्तुं ते आगताः। तेभ्यः कार्यशालापक्षतः स्वागतं सुस्वागतं वदामि। एवमेव विशिष्टाद्वैते निष्णाताः भवन्ति। अस्मान् बोधयितुम् आगताः सन्ति आचार्याः के रङ्गनाथाचार्याः। तानहं मञ्चम् आगत्य सभामिमाम् अलङ्कुर्वन्तु इति प्रार्थये। एतेपि विद्वांसः के ये देवनाथाचार्याणां शिष्याः, तेषाम् अधीने मीमांसाशास्त्रं सम्यक् अधीत्य तेनाली परीक्षायां प्रथमश्रेण्याम् उत्तीर्णतां सम्प्राप्य मुद्राङ्गुलिना मानिताः वर्तन्ते। एतैः न केवलं मीमांसाशास्त्रम् अपि तु वेदान्तशास्त्रमपि, नाम विशिष्टाद्वैतवेदान्तशास्त्रमपि तेषामेव आचार्याणाम् अधीने अधीतं वर्तते। सामान्यतया उच्यते भगवतः रामस्यापि चक्रवर्तितिरुमहन् इति किञ्चित् नाम दीयते। तद्वत् एतेषां पितृचरणाः तावत् तथा सुप्रसिद्धाः वर्तन्ते। वेलुकुडि कृष्णन् इति तेषाम् एते पौत्र औरसपौत्राः। अतः पितृचरणानां यादृशं गौरवं वर्तते, तादृशं गौरवं, तादृशी प्रसिद्धिः अपि एतेषामपि वर्तते। युवानः विद्वत्तल्लजाः, तेभ्यः अहं कार्यशालापक्षतः कलाशालापक्षतश्च स्वागतं सुस्वागतं वच्मि। एवमेव द्वैतवेदान्ते अस्मान् बोधयितुम् आगताः आचार्याः प्रह्लादजोषिमहाशयाः। तानहं प्रार्थये मञ्चम् अलङ्कुर्वन्तु इति। एतेपि विद्वांसः नानाशास्त्रनिष्णाताः। एवम् उत्तराधिमठे तेषां तथा प्रसिद्धिः, ते तत्र कार्यं कुर्वन्तः सन्ति। नैकशास्त्र वस्तुगत्या तदेव वच्मि। एते सर्वेपि विद्वांसः अनेकेषु शास्त्रेषु निष्णाताः, परन्तु अत्र केवलं वेदान्तविषये तेषां विचारः भवति। एते वस्तुगत्या एतेषां तथा औदार्यं वर्तते, उदारगुणः वर्तते। वस्तुगत्या अद्य रुचिराचार्याः इति प्रसिद्धाः, ते एव अत्र पत्रिकायां निर्दिष्टाः वर्तन्ते। तेषामेव अत्र उपन्यासः भवितव्यः आसीत्, परन्तु तेषाम् अनारोग्यकारणात् आगन्तुम् अशक्ताः ते जाताः। ह्यः सायङ्काले अस्माभिः प्रार्थना कृता,
झटित्येव बेङ्गलूर्तः किञ्चित् तत्काल कृत्वा तैः अनुमतिः दत्ता, तथा अस्माकम् उपरि कृपां कृत्वा तैः आगतम् इति कृत्वा तदर्थमपि अस्माकं पक्षतः कार्यशालापक्षतश्च पुनः स्वागतं सुस्वागतम् इति उक्त्वा एतान् आगतान् सर्वान् विदुषः सम्मानयितुम् अहं न्यायाधीशान् रामनाथमहोदयान् सम्प्रार्थये। विदुषां सकाशे इयं प्रार्थना यथा पत्रिकायां निर्दिष्टं तद्वत् 30 निमेषे अतः समयपरिपालनं तु किञ्चित् अपेक्षते। 10 निमेषाः नाम प्रायशः पञ्चाधिकाः निमेषाः इदानीं जाताः। तत् क्षान्त्वा भवद्भिः समये स्वकीयमत यतः अनेके विषयाः वक्तव्याः भवन्ति, परन्तु समयानुगुणं भवद्भिः विचारः प्रस्तोतव्यः इति सम्प्रार्थ्य अहं विरमामि। धन्यवादः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। यदविद्याविलासेन भूतभौतिकसृष्टयः तन्नौमि परमात्मानं सच्चिदानन्दविग्रहं। मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षि। श्रीगुरुभ्यो नमः। कृष्णं वन्दे जगद्गुरुम्। अत्र उपस्थितेभ्यः अस्मत्परमगुरुभ्यः श्रीमणिद्रविडशास्त्रिभ्यः नमस्कृत्य, अत्र उपस्थितान् विद्वत्तलजांश्च नमस्कृत्य यथामति अष्टमाध्यायस्य व्याख्यानं कर्तुम् इच्छामि। अत्र के विषयाः प्रतिपादिताः इति संक्षेपतः निरूपयिष्यामि। प्रथमतः अर्जुनस्य प्रश्नेन अयमध्यायः आरभ्यते। किं तद् ब्रह्म किमध्यात्मम् इति। तत्र ब्रह्म, कर्म, अध्यात्मम्, अधिदैवम्, अधियज्ञः, अधिभूतम् इति षण्णां पदानां कः अर्थः, अर्थविशेषाः के सन्ति इति तत्र प्रथमतः प्रश्नः। तदनन्तरं प्रयाणकाले नाम मरणकाले भगवतः ज्ञेयत्वं कथम् उपपद्यते इति च तत्र प्रश्नः कृतः अर्जुनेन। तस्य उत्तरं दातुं कृष्णः उपदेशम् आरभति। तत्र प्रथमतः अर्जुनस्य प्रश्नस्य समाधानम् उक्त्वा तत्क्रमेणैव तत्सर्वं निरूप्य ओङ्कारोपासना तत्र उक्ता। कथम् ओङ्कारस्य उपासना कर्तव्या इति, तस्य फलञ्च कथं भवति इत्यादिकम् उक्तम्। एवञ्च ओङ्कारोपासनया साक्षात् सद्यो मुक्तिस्तु न भवति, तत्र अर्चिरादिमार्गेण ब्रह्मलोकं प्राप्य ततः एव मुक्तिः इति तत्र निर्दिष्टं। तदर्थमेव मध्ये साक्षात् मुक्तिः कथं भवति, क्रममुक्तिः कथं भवति इति निरूपणं जातं। तदनन्तरञ्च अन्ते तत्र अर्चिरादिमार्गः, उत्तरायणमार्गः इति, दक्षिणायनमार्गः इति मार्गद्वयं तत्र निरूपितं।
एवं तत्र विषयाः अष्टमाध्याये सन्ति। इदानीम् अत्र किमस्ति इति किञ्चित् अन्तः गत्वा आलोचयामः। इदञ्च गीताशास्त्रं सर्वकर्मसन्न्यासपूर्वकात् आत्मज्ञानान् मोक्षः इत्ययम् अर्थं वक्तुं प्रवृत्तः वर्तते। शास्त्रमिदं प्रवृत्तं। तत्र अर्जुनस्य शोकमोहादिकं निरूप्य इदं शास्त्रम् आरब्धं। तदनन्तरं शोकमोहनिवृत्त्यर्थं ज्ञानम् अपेक्षितम् अर्जुनस्य। तदर्थं ज्ञानोपयोगितया निष्ठाद्वयं भगवता तत्र प्रतिपादितं, ज्ञाननिष्ठा एवं कर्मयोगनिष्ठा च। तदेव साङ्ख्ययोगः कर्मयोगः इति तत्र विभागः कृतः भगवता। एवञ्च तयोरेव सर्वत्र नाम सूत्रप्रायेण द्वितीयाध्याये भगवता तत्र साङ्ख्ययोगः कर्मयोगश्च इति द्वयं तत्र निरूपितं सूत्ररूपेण। तयोरेव विस्तरशः व्याख्यानम् अनन्तरेषु अध्यायेषु कृतः वर्तते। सद्यः अत्र अष्टमे अध्याये तस्यैव नाम साङ्ख्ययोगस्यैव साङ्ख्ययोग उपायत्वेनैव अयम् एकः मध्ये मार्गः, कर्मयोग-साङ्ख्ययोगयोः मध्ये एकः मार्गः, नाम एतदतिरिक्तो नास्ति, ज्ञानोपायभूतः मध्यवर्ती मार्गः अयं अक्षरब्रह्मोपासना इति, ओङ्काररूप ब्रह्मोपासना इति। अनेन उपासनेन कथं परब्रह्म प्राप्यते इति अस्मिन् अष्टमे अध्याये निरूप्यते। एवञ्च इतः पूर्वं सप्तमे अध्याये श्रीकृष्णेन यदुक्तं तत् श्रुत्वा अर्जुनस्य एवं सन्देहः आगतः। किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतञ्च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः इति। भवतु इदं सर्वं पूर्वं श्रुतमेव गते अध्याये अन्तिमश्लोकेषु। तत् स्मृत्वा अर्जुनः एवं पृच्छति। इदानीं प्रश्नः अत्र न अधिकतया वक्तव्यः, यतः सम्यक् अवगम्यते एतेषां कः अर्थः। एवञ्च प्रयाणकाले ज्ञेयत्वमुक्तं। यदा मरणं भविष्यति मरणकाले भगवन्नामस्मरणं कर्तव्यम् अथवा भगवतः सम्यक् स्मरणं कर्तव्यम् इत्युक्तम्। इदानीं मरणकाले देहस्य कदाचित् रोगादिकं भवति। इदानीं रोगस्य दुःखस्य उपर्येव अस्माकं ज्ञानं तिष्ठति, कथं भगवतः उपरि ज्ञानं तिष्ठति इति जिज्ञासा तु भवत्येव। एवञ्च मरणकाले सर्वं पिण्डीभूतमिव भवति, ज्ञानं तदा नैव भवति, अभिव्यज्यते। एवञ्च तत्काले कथं भगवतः स्मरणं कर्तुं शक्यते इति तत्र आशंका भवति। एतेषां षण्णां पदानाम् अर्थः कः इति एका जिज्ञासा। प्रयाणकाले च नाम मरणकाले कथं भगवतः स्मरणं कर्तुं शक्यते इति अपरा जिज्ञासा। तयोः इदानीम् एवं समाधानं वदति भगवान्। तत्र प्रथमतः अस्माभिः ज्ञातव्यं तु तत्र ब्रह्म नाम किम्, अध्यात्मं नाम किं, कर्म च किम् इति त्रयम् अत्र अवश्यं ज्ञातव्यं भवति। यतः ब्रह्म नाम अस्माभिः प्राप्तव्यं यद्वर्तते तदेव अक्षरम् इति भगवता प्रतिपादितम्। अक्षरं परमं ब्रह्म इति। न क्षरति इति अक्षरं, यस्य क्षयो नास्ति तदक्षरम् इति। वस्तुतः अक्षरशब्दः बहुत्र प्रयुज्यते। ओङ्काररूप अक्षरविशेषे एवं प्रधानेपि क्वचित् प्रयोगः वर्तते अक्षरशब्दस्य। इदानीं प्रकृते अक्षरेण कः ग्राह्यः इत्युक्तौ परमात्मैव अत्र ग्राह्यो भवति, नान्यः। यतः परमं यदक्षरं वर्तते तत् परमात्मातिरिक्तं न भवितुमर्हति। यतः अक्षरशब्दस्य न क्षरति इति खलु, क्षयो नास्ति यस्य इति। प्रधानं वा स्वीकरोतु, ओङ्कारादि विशेषं वा स्वीकरोतु, सर्वस्यापि क्षयः भवत्येव। तरत्यविद्यां विततां यस्मिन् हृदि निवेशिते योगी मायाममेयाय तस्मै विद्यात्मने नमः इति श्रुतौ यस्मिन् हृदि निवेशिते सति, यस्य ज्ञाने सति, यद्विषयकज्ञाने सति अविद्यां योगी तरति इत्यनेन
प्रधानरूपस्य नाम सिद्धान्ते यत् प्रधानत्वेन स्वीक्रियते माया इति तस्य नाशः अवगम्यते। एवञ्च तस्य अक्षरशब्दः मुख्यार्थता तत्र न सम्भवति। अक्षरशब्दस्य मुख्यया वृत्त्या प्रधानम् अर्थः इति वक्तुं न शक्यते माया। एवञ्च तत् अक्षरशब्दवाच्यं न। तर्हि कः अत्र अक्षरशब्दवाच्यः? ओङ्कारोऽपि अत्र अक्षरशब्दवाच्यो नास्ति। ओङ्कारस्य अक्षरप्राप्त्युपायत्वेनैव अग्रे कथनमस्ति। एवञ्च तत्रापि अक्षरत्वं साक्षात् न घटते। अतः शुद्धं चैतन्यं यद्वर्तते तस्यैव अत्र अक्षरशब्दवाच्यत्वम् इति ज्ञायते। भवतु। एवञ्च शुद्धं ब्रह्म यत् मुक्तप्राप्यं वर्तते तदेव अत्र अक्षरशब्दवाच्यं भवतु। अनन्तरम् अध्यात्म। अध्यात्मशब्देन अत्र कः ग्राह्यः इत्युक्तौ वस्तुतः शरीरप्रभृति अन्तः यद्वर्तते तत्सर्वम् अध्यात्मशब्देन व्यवह्रियते। सद्यः अत्र विवक्षितं तु यत् अक्षरशब्दनिर्दिष्टं शुद्धं ब्रह्म वर्तते तस्यैव जीवभावः अत्र अध्यात्मशब्देन निर्दिष्टः। एवञ्च यः उपासकः उपास्यश्च अत्र प्रतिपाद्यते अनयोः वस्तुतः भेदो नास्ति इति अत्र प्रतिपादितं भवति अनेन। एवञ्च स्वभावः नाम ब्रह्मणः यः प्रतिबिम्बरूपेण जीवभावः वर्तते स एव अत्र स्वभावः अध्यात्ममित्युच्यते। तदनन्तरं कर्म नाम किम् इत्युक्तौ तत्र भगवता एवम् उक्तं भूतभावोद्भवकरः विसर्गः कर्मसंज्ञितः। भूतभावोद्भवकरः इति भूतभावानां नाम सर्वस्यापि प्रपञ्चस्य इति चिन्तयतु। सर्वस्यापि प्रपञ्चस्य वस्तुजातस्य कार्यमात्रस्य उद्भवकरः तदेव कर्म इति। कथं कर्मणः सर्वोद्भवकर्तृत्वं सर्वोद्भवकारित्वं कथम् इति चेत् अत्र अयमपि विषयः एकः एवं निर्दिष्टः भवति। यदि परमात्मा साक्षात् प्रपञ्चवैचित्र्ये कर्ता स्यात् तर्हि वैषम्यनैर्घृण्यादिकम् आगच्छति। तदेव ब्रह्मसूत्रेष्वपि एवं विचार्य निर्णीतं। यदि परमात्मा सर्वकर्ता तर्हि कांश्चन सुखभाजान् जनयति, कांश्चन सुखभाजः जनयति, कांश्चन अत्यन्तदुःखभाजः जनयति। एवञ्च केचित् अत्यन्तदुःखिनः दृश्यन्ते, केचन अत्यन्तं सुखिनः दृश्यन्ते। एवं वैषम्यरूपेण उत्पादने सति वैषम्यनैर्घृण्यादिकम् आगच्छति। एते दोषाः ब्रह्मणि प्रसज्यन्ते इति शङ्कायां कर्मसापेक्षः एव भगवान् सर्वं सृजति इति तत्र ब्रह्मसूत्रेषु निर्धारितं। न वैषम्यनैर्घृण्ये सापेक्षत्वात् इति। एवञ्च प्रकृतेपि अत्र यत् कर्म इति उक्तं तस्य भूतभावोद्भवकरत्वम् उक्तम्। अनेन इदं ज्ञायते सर्वोऽपि प्रपञ्चः कर्मसापेक्षः एव, नाम कर्मसापेक्षः एव भगवान् सर्वं सृजति। भवतु अत्र इदमपि विचारणीयं भवति। यदि कर्मसापेक्ष एव करोति तर्हि भगवान् कुतः? कर्मणैव सः अन्यथा सिद्धः, कर्मणैव सर्वम् उत्पद्यते इत्येव उच्यताम्। इत्युक्तौ कर्मणः स्वभावजडस्य साक्षात् प्रपञ्चकर्तृत्वादिकं वक्तुं न शक्यते। ईक्षापूर्वककर्तृत्वं यत् अत्र लोके दृष्टं तदेव प्रपञ्चकर्तर्यपि वक्तव्यं। तच्च कर्मणि स्वभावजडे न सम्भवति। अतः तदतिरिक्तः ईश्वरस्तु वक्तव्यः। भवतु जीवः चेतनः एव खलु, तदाश्रितमेव कर्म प्रवर्तते इत्यपि वक्तुं न शक्यते। जीवेन अन्यथा सिद्धिः वक्तुं न शक्यते। वस्तुतः अत्र सिद्धान्ते जीवेश्वरयोर्भेदाभावात् अत्र जीवमाश्रित्य अन्यथा सिद्धिः वक्तुं न शक्यते। किञ्च इदमपि अत्र ज्ञातव्यं, प्रपञ्चस्य इदानीं कल्पादिसृष्टौ अथवा प्रारम्भसृष्टिः यः वर्तते, प्रारम्भसृष्टिः इत्युक्तौ महाप्रलयानन्तरं या सृष्टिर्वर्तते तत्काले जीवाः वस्तुतः स्थूल उपाधिभूताः सन्तः न सन्ति, स्थूलोपाध्यवच्छिन्नाः न सन्ति। तेषाम् उपाधयः नाम अन्तःकरणानि मायायां लीनाः सन्ति। इदानीम् अचेतनावस्थानां तेषाम् अचेतनप्रायाणां तेषां स्रष्टृत्वं वक्तुं न शक्यते। नाम तदधिष्ठितं कर्म जगज्जनयति इत्यादिकं वक्तुं न शक्यते। एवञ्च तत्र
परमात्माधिष्ठितत्वमेव तत्र कर्मणः वक्तव्यम्। एवञ्च तत्र कर्मणा वा जीवेन वा परमात्मनः अन्यथा सिद्धिः अत्र वक्तुं न शक्यते। एवञ्च परमात्मा कर्मसापेक्षः सन् जगत् सृजति इत्ययम् अत्र निर्धार्यते अयं विषयः। भवतु। अनन्तरं यदि गच्छामः, इदानीम् अत्यल्पः समयः वर्तते इति कृत्वा अग्रे यत् विवक्षितं तद् वदामि। एवञ्च एतादृशरूपेण अर्जुनप्रश्नस्य समाधानम् उक्तं, नाम षण्णां पदानाम् अर्थाः के इति संक्षेपतः तत्र निरूपितं। तत्र प्राधान्येन त्रयाणां विवरणम् अस्माभिः कृतम्। अनन्तरं प्रयाणकाले कथं ज्ञेयत्वम् इत्युक्तौ, वस्तुतः यदि जीवनदशायां जीवः अन्यदृष्टिविशिष्टः यदि भवति तर्हि प्रयाणकाले मरणकाले भगवन्तं स्मर्तुं न शक्तः भवति। तदेव तत्र उक्तं सदा तद्भावभावितः इत्यनेन। सदा तद्भावभावितः सन्नेव अन्तकाले तं स्मर्तुं शक्नोति, अन्तकाले तथा तं स्मृत्वैव तं प्राप्तुं शक्नोति इति तत्र उक्तम्। एवञ्च सदा तद्भावभावितः सन् जीवः अन्तकाले देहदुःखं नैव प्राप्नोति, तत्स्मरणमेव भविष्यति इति। एवञ्च केवलं परमात्मविषयकमेव इदं नास्ति, यं यं वापि स्मरन् भावं त्यजत्यन्ते कळेबरं तं तमेव इति कौन्तेय इति तत्र उक्तम्। एवञ्च यं यं देवताविशेषं स्मरन् अन्ते कळेबरं त्यजति तं तं रूपं प्राप्नोति इति। अत्र एवमपि वक्तुं शक्यते, देवतान्तरध्यानेन देवतास्वरूपप्राप्तिवत् देवतासारूप्यप्राप्तिरपि अत्र विवक्षिता इति। यथा पुराणेषु जडभरतादिदृष्टान्तैः अस्माभिः एवं ज्ञातुं शक्यते, बालां हरिणीं भावयन् सः अग्रिमे जन्मनि हरिणी रूपेणैव सः जायते इति। एवञ्च अत्र यं भावितवान् हरिणीविशेषं तद्रूपत्वेन तस्य जन्म नासीत्, तत् सारूप्यजन्म तस्य अभवत्। एवञ्च अनेन ज्ञायते सदा तद्भावभावितः सन् जीवः तत्सारूप्यं प्राप्तुं शक्नोति इत्यपि अत्र कश्चन अर्थः लभ्यते। एवञ्च मुक्तौ प्रकारान्तरञ्च किञ्चित् उक्त्वा अनन्तरं भगवता ओङ्कारोपासना एव प्राधान्येन अत्र प्रतिपादिता वर्तते। तत्र प्रश्नोपनिषदि यः पुनरेतं त्रिमात्रेण ओमित्येतेनैवाक्षरेण परं पुरुषमभिध्यायीत स तेजसि सूर्ये सम्पन्नः इत्यारभ्य स एतस्मात् जीवघनात् परात् परं पुरुषमुपैति इत्यादिकम् उक्तम्। एवञ्च अत्र त्रिमात्राविशिष्ट उपाधिकत्वेन परमात्मनः उपासने सति परब्रह्मलोक तत्र कार्यब्रह्मलोकप्राप्त्या तत्र सम्यग्ज्ञानं प्राप्य च मुक्तो भवति इति तत्र प्रतिपादितं भवति। तत्र त्रिमात्राविशिष्ट ओङ्कारोपहित ब्रह्मज्ञानं ब्रह्मोपासना तत्र विहिता। एवञ्च अत्र सोपाधिक ब्रह्मोपासना इति कृत्वा अयं निर्गुणोपासना इति वक्तुं न शक्यते। निर्गुणस्यैव उपासना, किन्तु उपाधिविशिष्टतया उपासना। एवञ्च एतादृश उपासनावशात् साक्षात् अस्य ब्रह्मज्ञानं न लभ्यते, सद्यो मुक्तिः न भवति। क्रमशः ब्रह्मलोकं प्राप्तस्य तस्य ब्रह्मलोके कृतश्रवणस्य ब्रह्मसाक्षात्कारं प्राप्तस्य च क्रमेण तदनन्तरं मुक्तिः इति तु वक्तव्यम्। तदा उच्यते ब्रह्मणा सह ते सर्वे सम्प्राप्ते प्रतिसञ्चरे परस्यान्ते कृतात्मानः प्रविशन्ति परं पदम् इति। हिरण्यगर्भस्य यदा 100 वयः पूर्यते तदा तल्लोकवासिनः ये कृतात्मानः भवन्ति, साक्षात् कृतात्मानः, तेषां ब्रह्मणा सह विदेहकैवल्यं भविष्यति इति तत्र पुराणवचनेषु ज्ञातुं शक्यते। एवमेव प्रकृतेऽपि भगवता इदमेव प्रतिपादितं, यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः इत्यारभ्य ये अक्षरब्रह्मोपासनमेवं कुर्वन्ति
ते मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः इति। ये एवं मदुक्ताम् अक्षरोपासनां यथोक्ताम् अनुष्ठानं कुर्वन्ति ते मद्भावं प्राप्नुवन्ति, मामेव उपेत्य पुनर्जन्म न प्राप्नुवन्ति इति तत्र प्रतिपादितम्। भवतु अत्र साक्षात् तत्प्राप्तिः फलत्वेन श्रूयते खलु। उपासनं ये उपासनं कुर्वन्ति ते मामुपेत्य पुनर्जन्म न प्राप्नुवन्ति इति साक्षादेव ज्ञायते खलु इति चेत् तत्र अनन्तरं भगवता एव साक्षादेवं प्रतिपादितम्। आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते इति। अनेन अक्षरोपासनेन यद् ब्रह्मलोकप्राप्तिः फलत्वेन लभ्यते तदारभ्य सर्वोऽपि अयं लोकः नश्वरः एव। नश्वरत्वादेव तल्लोकवासिनामपि नश्वरत्वम् अनिवार्यमेव। ये तु मां जानन्ति माम् उपाश्रित्य भवन्ति, नाम शुद्धं ब्रह्म, तत् अत्र अस्मत्शब्दार्थः शुद्धं ब्रह्म अक्षरपरब्रह्म यः प्रथमम् उक्तः। एवञ्च तादृशम् अक्षरस्वरूपं शुद्धं चैतन्यम् उपाश्रित्य ये भवन्ति ते तु अवश्यं मुक्ताः एव भवन्ति। ये तु माम् उपाश्रित्य न भवन्ति ते तु पुनरावर्तन्ते एव। भवतु तर्हि न पुनरावर्तते इति तु श्रुतिर्वर्तते छान्दोग्ये, न स पुनरावर्तते इति वर्तते। न स पुनरावर्तते इति श्रुतेः कः अर्थः वक्तव्यः इत्युक्तौ अस्मिन् कल्पे न पुनरावर्तते अथवा अस्य हिरण्यगर्भस्य जीवनपर्यन्तं न पुनरावर्तते। यदा तु ब्रह्मसाक्षात्कारः न लभ्यते तस्य साधकस्य सः अवश्यं पुनरावर्तते इत्येव इति तत्र उक्तं भवति। एवं तत्र अक्षरोपासकानां क्रममुक्तिमुक्त्वा सद्यो मुक्तिस्तु तत्र न भवति इति च उक्त्वा अन्ततो गत्वा तत्र मार्गद्वयं प्रतिपादितं, धूममार्गः एवं अर्चिरादिमार्गः इति। तत्र अर्चिरादिमार्गः उपासकानां प्रसिद्धः मार्गः, धूममार्गश्च कर्मिणां प्रसिद्धः मार्गः। ये च कर्मिणः ते मरणानन्तरं धूमादिक्रमेण पितृलोकं गच्छन्ति, तस्यैव पितृलोकस्य स्वर्गः इति नामान्तरं, चन्द्रलोकः इति च नामान्तरं। तत्र च स्वकृतं पुण्यं सर्वम् अनुभूय पुनः प्रत्यावर्तन्ते। ये तु पुनः उपासकाः सन्ति, सगुणब्रह्मोपासकाः वा अथवा कार्यब्रह्मोपासकाः वा तत्तद्देवतोपासकाः, ते अर्चिरादिमार्गेण तत्तद्देवतां प्राप्य क्रममुक्तिं प्राप्नुवन्ति यदि ब्रह्मसाक्षात्कारः तेषां भविष्यति। अन्यथा तु ते अवश्यं पुनर्निवर्तन्ते इति अत्र ब्रह्म आरभ्य सर्वस्यापि लोकस्य अत्र कालपरिमितित्वेन कालपरिच्छिन्नत्वं उक्त्वा नश्वरत्वञ्च उक्त्वा ब्रह्मज्ञानमेव परमागतिः ब्रह्मैव। एवञ्च ब्रह्मज्ञानमेव सर्वैः प्रापणीयं वर्तते। उपासना तु तत्र मध्ये एकः मार्ग एव, साधनविशेष एव इति च तत्र उक्त्वा अस्य विशेषस्य अस्य अध्यायस्य व्याख्यां कृत्वा स्थापयामि। सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः, पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्, लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम्, अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्।